ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते णिच् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 12 पाठः गतपाठः प्रवृत्तः। 12 अस्मिन् पाठे आदौ वयं तत्र विगतपाठे यद्वार्तिकं यच्च सूत्रम् आरब्धं तयोः उदाहरणानि दृष्टवन्तः। तत्र उक्तम् आदौ प्रलम्भन अभिभवपूजासु लियः नित्यम् आत्मम् अशितिवाच्यम् इति। ततः आत्मनेपदविधायकं सूत्रं लियः सम्माननशालीनीकरणयोश्च इति। तस्य च अर्थः दृष्टः यत् लीङ् लियोः ण्यन्तयोः आत्मनेपदं स्यात् अकर्तृगेऽपि फले पूजाभिभवयोः प्रलम्भने चार्थे इति। तत्र जटाभिर्लापयते पूजाम् अधिगच्छति इत्यर्थः। श्येनः वर्तिकाम् उल्लापयते अभिभवति इत्यर्थः। उल्लापयते वञ्चयति इत्यर्थः इति। एतानि उदाहरणानि तेषु अर्थेषु दृष्टानि। ततः अग्रे भीधातोः विषये केचन विशेषाः पठिताः। तत्र सूत्रमादौ आत्मविधायकं पठितं बिभेतेर्हेतुभये इति। बिभेतेः एचः आत्मं वा स्यात् प्रयोजकात् भयं चेत् इति। अणौ परतः च इदं कार्यं भवति। ततः भीष्म्योर्हेतुभये इति सूत्रं पठितम् आत्मनेपदविधायकम् आभ्यां ण्यन्ताभ्याम् आत्मनेपदं स्यात् हेतोः चेत् भयस्मयौ। तत्रोक्तं सूत्रे भयग्रहणं धात्वर्थोपलक्षणम् इति। उदाहरणं दृष्टं मुण्डो भापयते। अत्र हेतुः यः वर्तते मुण्डः तस्मादेव भयम्, अतः इदम् आत्मं भवति, आत्मनेपदञ्च भवति। तदनन्तरं भियो हेतुभये शुक् इति पठितं। तस्य अर्थः दृष्टः ईकारान्तस्य भियः शुक् स्यात् नौ हेतुभये भीषयते इति तत्र रूपं साधितम्। ततः नित्यं स्मयतेः इति सूत्रम् अग्रे अस्माभिः पठितं। स्मयतेः एचः नित्यमात्मं स्यात् णौ हेतोः स्मये, हेतोः सकाशात् स्मयः अस्ति चेत्। जटिलः विस्मापयते इति उदाहरणं दृष्टं। प्रत्युदाहरणं तु हेतोश्चेत् भयम् इत्युक्तेः नेह नाम अत्र न भवति, क्व कुञ्चिकया एनं भाययति। तत्र केशबन्धविशेषः कुञ्चिका इति च उक्तम्। अत्र यस्मात् भीतिः जायमाना वर्तते तत्तु करणरूपं कुञ्चिकाख्यं, नाम कुञ्चिका करणमत्र भवति। अतः हेतोः भयमत्र नास्ति इति कृत्वा प्रकृते तत्र आत्वं न भवति। णिचि परतः वृद्धिः आयादेशे सति भाययति इति भवति। नैव विस्मापयति, स्मिङ् धातोः सन्दर्भः खलु एषः। स्मि णिचि वृद्धौ आयादेशे स्मायि विउपसर्गपूर्वकतः विस्माययति इत्यादीनि रूपाणि भवन्ति।
इति एतावन्तं विशेषं पठित्वा ततः परं तत्र अग्रे काव्यप्रयोगस्य साधुत्वं चिन्तयन् ग्रन्थकारः यद्यत् उक्तवान् अस्ति तत्र कञ्चन भागं वयं गते पाठे पठितवन्तः। तत्र उक्तं यत् कथं तर्हि विस्मापयन् विस्मितम् आत्मवृत्तौ इति। नाम अयं प्रयोगः कथं युज्यते? तत्र काव्यं यदि पठामः तर्हि तत्र ज्ञायते यत् मनुष्यवाचा इति करणादेव हि तत्र स्मयः, नाम हेतोः स्मयः नास्ति। तत्र कर्णरूपिणी या मनुष्यवाग् वर्तते ततः तत्र स्मयः, नाम तस्याः सकाशात् स्मयः वर्तते। अन्यथा शानजपि स्यात् इत्युक्तम्। ततः विस्मापयमानः अथवा विस्मायमानः इति शानजन्तस्यापि तत्र प्रयोगः स्यात्। एवं किल? नाम मनुष्यवाचः स्मयप्रयोजकत्वं यदि अत्र स्वीक्रियेत तर्हि तदेव आत्वं स्यात्। तथा चेत् भीष्मयोर्हेतुभयत्वेन आत्मनेपदत्वं स्यात्। ततः च तत्र शानच् स्यात्, शत्रुप्रत्ययः न स्यात्। परस्मैपदिभ्यः शत्रुप्रत्ययः भवति, आत्मनेपदिभ्यः धातुभ्यः शानच् प्रत्ययः भवति। सत्यम् अर्धाङ्गीकारेण तस्य परिहारः उक्तः। विस्माययन् इत्येव पाठः इति साम्प्रदायिकाः, नाम काव्यसम्प्रदायिनः अत्र केचन विस्माययन् इत्येव पाठः वर्तते, विस्मापयन् इति पाठस्तु नास्ति इति कथयन्ति। इति एतावत् पर्यन्तम् अस्माभिः गते पाठे विचारितं। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। एतं विचारं पठामः एव, नाम रघुवंशकाव्यस्य प्रयोगमादाय यः विचारः आरब्धः वर्तते तत् पुनः व्याख्यायां पठित्वा अग्रे गमिष्यामः। कथमिति रघुवंशकाव्ये तमार्यगृह्यं निगृहीतधेनुः मनुष्यवाचा मनुवंशकेतुं विस्मापयन् विस्मितमात्मवृत्तौ सिंहोरुसत्वं निजगादसिंहः इति। ततः इति श्लोके विस्मापयन् इति कथमित्याक्षेपः? प्रयोजकात् भयाभावेन आत्वपुगनुपपत्तेः इति भावः। ननु मनुष्यवागेव तत्र प्रयोजिका इत्यतः आह मनुष्येति मनुष्यवाचेति तृतीयान्तगम्यकरणात् मनुष्यवागात्मकादेव हि तत्र स्मयः। ननु करणभूतापि मनुष्यवाक् प्रयोजिका कुतः न इत्यतः आह अन्यथेति मनुष्यवाचः स्मयप्रयोजकत्वमभ्युपगम्य आत्वाश्रयणे भीष्मयोर्हेतुभये इत्यात्मनेपदमपि स्यादित्यर्थः। स्मयोऽत्र प्रयोजकमूलको नेति युक्तमेव, किन्तु आत्वपुगाक्षेपो न युज्यते इति अर्धाङ्गीकारेण परिहरति। सत्यमिति विस्मापयन्नित्येवेति नौ आयादेशे स्मायि इत्यस्मान् लटः शतरि शपि णेर्गुणायादेशे विस्माययन्नित्येव कालिदासो महाकविः प्रायुङ्क्ता। विस्मापयन्निति पकारपाठस्तु लेखकप्रमादकृत इति भावः इति तत्रोक्तम्। इति एतावान् विशेषः कश्चन अत्र प्रवृत्तः। एतावत् पर्यन्तः व्याख्याभागः पठितः। अयम् अस्माकं क्रमे 12 पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे णिच् प्रकरणस्य तत्र 13 पाठः आरब्धो भवति। इदानीम् अग्रे विमर्शः कर्तव्यः वर्तते, नाम तदेव विस्मापयन् इति यः प्रयोगः
लेखकप्रमादाद् दृश्यते रघुवंशे, सः प्रयोगः साधयितुं शक्यते, तस्य प्रयोगस्यापि सिद्धिः भवितुम् अर्हति। तदेव यद्वा इति कृत्वा आरब्धवान् अस्ति ग्रन्थकारः। तत्र उक्तं किं, यद्वेति, मूले पश्यन्तु, यद्वा मनुष्यवाक् प्रयोज्यकर्त्री विस्मापयते, तथा सिंहः विस्मापयन्, तया सिंहः विस्मापयन् इति ण्यन्ताण्णौ शता इति व्याख्येयम्। एवं रीत्या अत्र विमर्शः क्रियमाणः वर्तते। इदानीम् एषा पङ्क्तिः अवगन्तव्या, व्याख्याता बोधयन्नस्ति। यद्यपि ण्यन्तात् णिः यदा विधीयते तदा का व्यवस्था भवति इति वयं पूर्वं पठितवन्तः स्मः। तथापि क्रमशः गच्छामः। कथयति, राजा दिलीपः विस्मयते, एवं खलु। इदानीम् अस्य श्लोकस्य अर्थः, रघुवंशे च प्रसङ्गः, तत्सर्वम् अस्माकं बुद्धौ भवतु, ततः परमेव तत्रत्यं विषयं वयम् अवगन्तुं शक्नुमः। तर्हि राजा दिलीपः विस्मयते, नाम विस्मयं प्राप्नोति। तं सिंहोच्चारिता मनुष्यवाक् प्रयोजयति, विस्मापयते मनुष्यवाग् राजानम्, एवं खलु। इति अस्याः मूले या पङ्क्तिः अस्ति तस्याः पङ्क्तेः अर्थस्य व्याख्यानम् उच्यमानमस्ति। किं, यद्वा मनुष्यवाक् प्रयोज्यकर्तृ विस्मापयते, एवं खलु। कथयति, तं कं राजानं दिलीपं, सिंहोच्चारिता मनुष्यवाक्, तत्र प्रसङ्गः आगच्छति खलु रघुवंशे। सिंहः मनुष्यस्य वाचम् उच्चारयति, सिंहोच्चारिता मनुष्यवाक् प्रयोजयति, विस्मापयते मनुष्यवाक् राजानम्। अत्र मनुष्यवाक् प्रयोजककर्त्री इति, एवं खलु। राजा तु कर्तेति स्थितिः, एवं खलु। नाम राजा प्रयोज्यकर्ता वर्तते, मनुष्यवाक् प्रयोजककर्त्री वर्तते, नाम प्रयोजिका वर्तते इति भावः। अतः प्रयोज्यस्य राज्ञः कर्त्री, नाम तस्य प्रेरयित्री अस्ति मनुष्यवाक्, एवं किल। अग्रे कथयति, राजा अत्र स्मयस्य प्रयोजककर्तृभूतमनुष्यवाङ्मूलकत्वाद् आत्वे पुक्, खलु। नाम स्मयः यः वर्तते तत् प्रयोजककर्तृभूतमनुष्यवाङ्मूलकत्वात्, नाम मनुष्यवाचः मूले प्रयोजककर्तृत्वं वर्तते, मनुष्यवाक् प्रयोजककर्त्री अस्ति इत्युक्तं खलु। मूले अपि च प्रयोजकस्य हेतुः इति नाम उक्तं खलु। अत्र नाम मनुष्यवाचः हेतुत्वं प्रतिपाद्यमानमस्ति इति भावः। कुतः, आत्वं पुक् च अपेक्षितं खलु। तदेव कथयति, आत्वे पुक्। मूले प्रयोज्यकर्त्री इत्येव पाठः, मूले तु प्रयोज्यकर्त्री इति दृश्यते खलु, मनुष्यवाक् प्रयोज्यकर्त्री, तत्र संशयः जायते। नाम एषः तु प्रयोजककर्त्री इति कथयति, मूले प्रयोज्यकर्त्री इति कथयति। तत् नाम प्रयोजककर्त्रीत्यर्थः, नाम मूले प्रयोज्यकर्त्री इत्यस्य पाठस्य प्रयोजककर्त्री इत्येव अर्थः। कथं, प्रयोज्यः कर्ता यस्याः सा प्रयोज्यकर्त्री इति बहुव्रीह्याश्रयणात् सङ्गतिः एव अस्ति तत्र, परन्तु तत्र कर्मधारयः न, तत्र बहुव्रीहिः वर्तते। प्रयोज्यः कर्ता यस्याः सा प्रयोजककर्त्री इति बहुव्रीह्याश्रयणात्, अतः प्रयोजककर्त्री एषा प्रयोज्यकर्त्री अस्ति। प्रयोज्यकर्त्री इति पक्षे तु कर्मधारयः, प्रयोजककर्त्री प्रयोज्यकर्त्री इति मूले यदुक्तं तत्र तु बहुव्रीहिः वर्तते।
कथयति प्रयोजककर्त्री इत्येव पाठः सुगमः। यदि मूले प्रयोजककर्त्री इत्येव उच्येत तर्हि स एव पाठः वस्तुतः सरलतया निर्भ्रान्तः च स्यात्, बहुव्रीहेः कल्पना न कर्तव्या स्यात् इति कथयति खलु। अग्रे तां विस्मापयमानां प्रयोजककर्त्रीं मनुष्यवाचं प्रयोजयति सिंहः विस्मापयति। तां विस्मापयमानां प्रयोजककर्त्रीं नाम विस्मापयमाना वर्तते या प्रयोजककर्त्री मनुष्यवाक्, तां वाचं प्रयोजयति सिंहः। एवं खलु, विस्मापयति। इदानीं तदेव मनुष्यवाचः तत्र प्रयोजककर्तृत्वं प्रतिपादितम्। अग्रे कथयति स्मापि इति अण्यन्ताण्णौ प्रथमणेर्लोपे, यथा चोरयति इत्यत्र दृष्टं खलु। स्मापि इत्यस्मात् शत्रुप्रत्यये शपि णेर्गुणे अयादेशे विस्मापयन्निति भवतीति अभिप्रेत्य आह तया सिंहः इति। वा न वा? तया सिंहः इति अग्रे कथयति प्रयोजककर्तरि तृतीया। तया सिंहः विस्मापयन् अण्यन्ताण्णौ शता इति तदेव कथयति आत्मनेपदं भीष्मि प्रकृतिकण्यन्तादेव न तु ण्यन्तप्रकृतिकण्यन्तादिति भावः। अवगतं किल? नाम अत्र णिच्चद्वयं वर्तते। विस्मापयमानां प्रयोजककर्त्रीं मनुष्यवाचं सिंहः प्रयोजयति। एवं खलु। अतः स्मापि इति नाम विस्मापयमानम् इत्यत्र इत्येतस्मिन् अर्थे स्मापि इति यः धातुः ण्यन्तः साधितः ततः पुनः ण्यन्तः धातुः क्रियते। णिच्द्वयम् अत्र वर्तते। एवं खलु। भीष्मी प्रकृतिकम् आत्मनेपदं तु ण्यन्तादेव भवति, न तु ण्यन्तप्रकृतिकण्यन्तात्। नाम ण्यन्तादपि णिच् यः कृतः वर्तते ततः णिच् न भवति इति भावः। एवं खलु। मनुष्यवाक् प्रयोजककर्त्री अत्र वर्तते, नाम सा विस्मापयन्ती वर्तते। हेतुत्वं तस्यां वर्तते। तथा विवक्षया तादृश अत्र व्याख्यानात् तया सिंहः विस्मापयति। अतः प्रकृतिर्ण्यन्तात् णौ तत्र शत्रुप्रत्ययः सम्भवति, तदा आत्मनेपदमेव अपेक्षितम् इति नास्ति। परन्तु एतादृशव्याख्याने महत् गौरवं भवति, कथञ्चित् प्रयोगः साधनीयः भवति इत्येव अस्ति अत्र। अतः एवमपि प्रकारान्तरेण काव्यप्रयोगाः साध्यन्ते। तत्र सन्ति मार्गाः व्याकरणे। यदि चिन्तनं कुर्मः तदा प्रयोगाणां सिद्धिः भवितुम् अर्हति। यदि एवमपि पाठः तत्र दृश्यमानः अस्ति तर्हि। परन्तु प्रकृते नाम विस्माययन् इत्येव पाठः अत्र अस्ति इति साम्प्रदायिकाः केचन कथयन्ति इति इति पथः आश्रयणं लाघवाय अस्ति। किञ्च तत्र छन्दोभङ्गापत्तिः अपि नास्ति, स्वीकर्तुं शक्यते। तथापि अस्तु, विस्मापयन् इत्येव सर्वत्र पाठः दृश्यमानः वर्तते पुस्तकेषु। तर्हि तस्य एवं ण्यन्ताण्णौ शत्रुप्रत्ययं पुरस्कृत्य वयं विस्मापयन् इति प्रयोगं कर्तुं शक्नुमः। तदेव प्रयोजककर्त्री मनुष्यवाग् भवति, सा विस्मापयते। तत्र
ण्यन्तः स्मापि इति नाम विस्मापि इत्येतस्मात् नाम तया पुनः अग्रे विस्मापयति इत्येतस्मिन् अर्थे पुनः ण्यन्तार्णौ सति तत्र शत्रुप्रत्ययः सम्भवति इति कश्चन विषयः अत्र प्रतिपादितः। इदानीम् अत्र कथं नाम ण्यन्तार्णौ कथम् अस्य सङ्गतिः पूर्णतया भवेत् इति पुनः पुनः पठित्वा चिन्तनं कृत्वा अत्र स्पष्टः एव अस्ति, विषयः सर्वोपि लिखितः वर्तते। तदेव अत्र इदमेव अस्ति, अत्र एकः स्वार्थे णिच् वर्तते, अपरः हेतुमण्णिच् वर्तते इति नास्ति, इति नास्ति। अत्र तु हेतुमण्यन्तादेव हेतुमण्णिच् वर्तते। हेतुमण्णिच् यः वर्तते स्मिङ् प्रकृतिकं, तस्मात् तु आत्मनेपदं तस्य तु आत्मनेपदत्वाद् शानजेव सम्भवति, परन्तु हेतुमण्यन्तादपि णिचयः विहितः। तत्र णेर्लोपः इति प्राक्तनस्य च लोपः भवति, तस्मात् तु आत्मनेपदत्वं न विहितं खलु। अतः तस्मात् तस्य तु परस्मैपदित्वात् तत्र शत्रुप्रत्ययः सम्भवत्येव। अतः परम्परया प्रकृते एवं रीत्या विस्मापयन् इति प्रयोगः साधयितुं शक्यते इति अत्र अयं विशेषः उक्तः वर्तते। अस्तु, अयं विचारः अत्र सम्पन्नः भवति। इदानीं वयम् अग्रे के विचाराः सन्ति तत्र ग्रन्थे तान् विचारान् पठामः। अग्रे सूत्रं वर्तते, तत्र स्फायि इति धातुः भवति किल, भ्वादिगणे अस्माभिः स्फायि इति धातुः पठितः। तस्य धातोः णिचि विशेषः उच्यमानः वर्तते। सूत्रमस्ति स्फायोवः इति। तत्र स्फायः इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। वः इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। क्षन्तव्य व्याख्याता कथयति णौ शेषपूर्णं मूले पश्यामश्चेत् णौ तावदेव इत्येव उक्तम्। कुतः अयमर्थः लभ्यते नाम णौ इति कथयति अर्तिह्रि इत्यतस्तदनुवृत्तेरिति भावः। तर्हि कः अर्थः? स्फाय् अथवा स्फायि इति यः धातुः वर्तते तस्य स्थाने वकारादेशः भवति, स च अलोन्त्यस्य इति परिभाषया अन्त्यस्य एव भवति। अतः स्फाय् इति धातौ यः यकारः अस्ति तस्य यकारस्य स्थाने वकारः भवति इति। एवं खलु। अतः तत्र स्फायि तत्र ईदित् भवति, तत्र ईकारस्य इति संज्ञानन्तरं स्फाय् इति भवति। तस्य यकारस्य स्थाने वकारादेशः स्फावु इति जायते। स्फावि इति धातुः अत्र सम्पद्यते। गत्यर्थकः एव नैव, वृद्ध्यर्थकः। स्फायि वृद्धौ इति भ्वादौ अयं धातुः पठ्यते। मूले एकम् उदाहरणं प्रदत्तं वर्तते, अन्यानि उदाहरणानि वयं पश्यामः। तत्र लठि परस्मैपदपक्षे स्फावयति, स्फावयतः, स्फावयन्ति, स्फावयसि, स्फावयथः, स्फावयथ, स्फावयामि, स्फावयावः, स्फावयामः। आत्मनेपदपक्षे स्फावयते, स्फावयेते, स्फावयन्ते, स्फावये, स्फावयसे, स्फावयेथे, स्फावयध्वे, स्फावये, स्फावयावहे, स्फावयामहे। लिटि परस्मैपदपक्षे स्फावयाञ्चकार, स्फावयाञ्चक्रतुः, स्फावयाञ्चक्रुः, स्फावयाञ्चकर्थ, स्फावयाञ्चक्रतुः, स्फावयाञ्चक्र, स्फावयाञ्चकार, स्फावयाञ्चकर, स्फावयाञ्चकृभ, स्फावयाञ्चकृम। भुवलिटि स्फावयां बभूव, स्फावयां बभूवतुः, स्फावयां बभूवुः, स्फावयां बभूविथ, स्फावयां बभूवथुः, स्फावयां बभूव,
स्फावयां बभूव स्फावयां बभूविव स्फावयां बभूविम असिलिटि स्फावयामास स्फावयामासतुः स्फावयामासुः स्फावयामासिथ स्फावयामासथुः स्फावयामास स्फावयामास स्फावयामासिव स्फावयामासिम आत्मनेपदपक्षे स्फावयाञ्चक्रे स्फावयाञ्चक्राते स्फावयाञ्चक्रिरे स्फावयाञ्चक्रिषे स्फावयाञ्चक्राथे स्फावयाञ्चक्रिड्वे स्फावयाञ्चक्रे स्फावयाञ्चक्रिवहे स्फावयाञ्चक्रिमहे ततः तत्र लुटि परस्मैपदपक्षे स्फावयिता स्फावयितारौ स्फावयितारः स्फावयितासि स्फावयितास्थः स्फावयितास्थ स्फावयितास्मि स्फावयितास्वः स्फावयितास्मः आत्मनेपदपक्षे स्फावयिता स्फावयितारौ स्फावयितारः स्फावयितासे स्फावयितासाथे स्फावयिताद्वै स्फावयिताहे स्फावयितास्वहे स्फावयितास्महे ततः लृटि परस्मैपदपक्षे स्फावयिष्यति स्फावयिष्यतः स्फावयिष्यन्ति स्फावयिष्यसि स्फावयिष्यथः स्फावयिष्यथ स्फावयिष्यामि स्फावयिष्यावः स्फावयिष्यामः आत्मनेपदपक्षे स्फावयिष्यते स्फावयिष्येते स्फावयिष्यन्ते स्फावयिष्यसे स्फावयिष्येथे स्फावयिष्यध्वे स्फावयिष्ये स्फावयिष्यावहे स्फावयिष्यामहे लोटि परस्मैपदपक्षे स्फावयतु स्फावयतात् स्फावयतां स्फावयन्तु स्फावय स्फावयतात् स्फावयतं स्फावयत स्फावयानि स्फावयाव स्फावयाम आत्मनेपदपक्षे स्फावयतां स्फावयेतां स्फावयन्तां स्फावयस्व स्फावयेथां स्फावयध्वं स्फावयै स्फावयावहै स्फावयामहै ततः लङि परस्मैपदपक्षे अस्फावयत् अस्फावयताम् अस्फावयन् अस्फावयः अस्फावयतम् अस्फावयत अस्फावयम् अस्फावयाव अस्फावयाम आत्मनेपदपक्षे अस्फावयत अस्फावयेताम् अस्फावयन्त अस्फावयथाः अस्फावयेथाम् अस्फावयध्वम् अस्फावये अस्फावयावहि अस्फावयामहि विधिलिङ्गे परस्मैपदपक्षे स्फावयेत् स्फावयेतां स्फावयेयुः स्फावयेः स्फावयेतं स्फावयेत स्फावयेयं स्फावयेव स्फावयेम आत्मनेपदपक्षे स्फावयेत स्फावयेयातां स्फावयेरन् स्फावयेथाः स्फावयेयाथां स्फावयेध्वं स्फावयेय स्फावयेवहि स्फावयेमहि ततः आशीलिङ्गे परस्मैपदपक्षे स्फाव्यात् स्फाव्यास्तां स्फाव्यासुः स्फाव्याः स्फाव्यास्तं स्फाव्यास्ता स्फाव्यासं स्फाव्यास्व स्फाव्यास्म आत्मनेपदपक्षे स्फावयिषीष्ट स्फावयिषीयास्तां स्फावयिषीरन् स्फावयिषीष्ठाः स्फावयिषीयास्थां स्फावयिषीढ्वं स्फावयिषीय स्फावयिषीवहि स्फावयिषीमहि लुङि परस्मैपदपक्षे अपिष्फवत् अपिष्फवताम् अपिष्फवन् अपिष्फवः अपिष्फवतम् अपिष्फवता अपिष्फवम् अपिष्फवाव अपिष्फवाम आत्मनेपदपक्षे अपिष्फवता अपिष्फवेताम् अपिष्फवन्त अपिष्फवथाः अपिष्फवेथाम् अपिष्फवध्वम् अपिष्फवे अपिष्फवावहि अपिष्फवामहि ततः लृङि परस्मैपदपक्षे अस्फावयिष्यत् अस्फावयिष्यताम् अस्फावयिष्यन् अस्फावयिष्यः अस्फावयिष्यतम् अस्फावयिष्यत अस्फावयिष्यम् अस्फावयिष्याव अस्फावयिष्याम आत्मनेपदपक्षे अस्फावयिष्यत अस्फावयिष्येताम् अस्फावयिष्यन्त अस्फावयिष्यथाः अस्फावयिष्येथाम् अस्फावयिष्यध्वम् अस्फावयिष्ये अस्फावयिष्यावहि अस्फावयिष्यामहि इति इमानि रूपाणि भवन्ति
इदानीम् अग्रे शद्लु शातने इति धातोः सन्दर्भे विशेषः उच्यमानः अस्ति। कोऽयं विशेषः इति चेत् तत्र सूत्रं पठ्यते। शदेरगतौ तः। अयं धातुः शद्ल इति भ्वादिगणे अस्माभिः पठितः आसीत्। तत्र शदेः इति षष्ठ्यन्तं भवति, आगतौ इति सप्तम्यन्तं भवति, ताः इति प्रथमान्तं भवति। पश्यन्तु, अस्यापि नानार्थकत्वं, धातूनां नानार्थकत्वं भवत्येव। तत्र शातनार्थे पठितश्चेत् अत्र अगतौ इत्युच्यमानं वर्तते, नाम गत्यर्थकोऽपि भवति अयं धातुः। अगतौ तत्त्वं, परन्तु तत्र यदि गत्यर्थकः वर्तते तदा तु इदं तत्त्वं न इति भावः। नाम अयं तकारान्तादेशः न भवति, एतेन सूत्रेण यः वक्ष्यते। व्याख्याता कथयति अर्तिह्रि इत्यतः णौ इत्यनुवृत्तं मत्वा अनुवृत्तिं मत्वा आह शदेर्णाविति मूले पश्यन्तु। शदेः तोन्तादेशः स्यान्न तु गतौ इति व्याख्याता कथयति। तोन्तादेश इति तकार इत्यर्थः, अकारः उच्चारणार्थः। तर्हि तत्र तदेव शत् णिच् नैव, धातुः तु षद्, मूलतः धातुस्तु षद्, अतः अलोन्त्यस्य इति परिभाषया दकारस्य स्थाने तकारः भवति। एवं खलु। अतः शत् णिच् उपधः वृद्धिः, शात् इ शाति इति धातुः अत्र सिद्धः भवति। अगत्यर्थः अत्र वर्तते इत्यपि स्मर्तव्यम्। शातनम् इत्येतस्य विनाशनम् इत्यपि अर्थाः कोशेषु दृश्यन्ते। अन्यः गतिभिन्नः अर्थः अत्र द्रष्टुं शक्यते। अस्तु, तत्र लटिपरस्मैपदपक्षे शातयति शातयतः शातयन्ति, शातयसि शातयद्धः शातयथ, शातयामि शातयावः शातयामः। आत्मनेपदपक्षे शातयते शातयेते शातयन्ते, शातयसे शातयेथे शातयध्वे, शातये शातयावहे शातयामहे। लिटिपरस्मैपदपक्षे शातयाञ्चकार शातयाञ्चक्रतुः शातयाञ्चक्रुः शातयाञ्चकर्थ शातयाञ्चक्रतुः शातयाञ्चक्र, शातयाञ्चकार शातयाञ्चकर शातयाञ्चकृप शातयाञ्चकृम। भुविलिटि शातयां बभूव शातयां बभूवतुः शातयां बभूवुः, शातयां बभूविथ शातयां बभूवथुः शातयां बभूव, शातयां बभूव शातयां बभूविव शातयां बभूविम। असिलिटि शातयामास शातयामासतुः शातयामासुः, शातयामासिथ शातयामासथुः शातयामास, शातयामास शातयामासिव शातयामासिम। लुटि परस्मैपदपक्षे शातयिता शातयितारौ शातयितारः शातयितासि शातयितास्थः शातयितास्था, शातयितास्मि शातयितास्वः शातयितास्मः। आत्मनेपदपक्षे शातयिता शातयितारौ शातयितारः शातयितासे शातयितासाथे शातयिताध्वे, शातयिताहे शातयितास्वहे शातयितास्महे। लृटि परस्मैपदपक्षे शातयिष्यति शातयिष्यतः शातयिष्यन्ति, शातयिष्यसि शातयिष्यथः शातयिष्यथ, शातयिष्यामि शातयिष्यावः शातयिष्यामः। आत्मनेपदपक्षे शातयिष्यते शातयिष्येते शातयिष्यन्ते, शातयिष्यसे शातयिष्येथे शातयिष्यध्वे, शातयिष्ये शातयिष्यावहे शातयिष्यामहे। लोटि परस्मैपदपक्षे शातयतु शातयतात् शातयतां शातयन्तु, शातय शातयतात् शातयतं शातयत, शातयानि शातयाव शातयाम। आत्मनेपदपक्षे शातयतां शातयेतां शातयन्तां, शातयस्व शातयेथां शातयध्वं,
शातयै शातयावहै शातयामहै। लङि परस्मैपदपक्षे अशातयत् अशातयताम् अशातयन् अशातयः अशातयतम् अशातयत अशातयम् अशातयाव अशातयाम। आत्मनेपदपक्षे अशातयत अशातयेताम् अशातयन्त अशातयथाः अशातयेथाम् अशातयध्वम् अशातये अशातयावहि अशातयामहि। विधिलिङ्गि परस्मैपदपक्षे शातयेत् शातयेतां शातयेयुः शातयेः शातयेतं शातयेत शातयेयं शातयेव शातयेम। आत्मनेपदपक्षे शातयेत शातयेयातां शातयेरन् शातयेथाः शातयेयाथां शातयेध्वं शातयेय शातयेवहि शातयेमहि। आशीलिङ्गि परस्मैपदपक्षे शात्यात् शात्यास्तां शात्यासुः शात्याः शात्यास्तं शात्यास्ता शात्यासं शात्यास्व शात्यास्म। आत्मनेपदपक्षे शातयीषीष्ट शातयीषीयास्तां शातयीषीरन् शातयीषीष्ठाः शातयीषीयास्तां शातयीषीढ्वं शातयीषीय शातयीषीवहि शातयीषीमहि। ततः लुङि परस्मैपदपक्षे अशीशतत् अशीशतताम् अशीशतन् अशीशतः अशीशततम् अशीशतत अशीशतम् अशीशताव अशीशताम। आत्मनेपदपक्षे अशीशतत अशीशतेताम् अशीशतन्त अशीशतथाः अशीशतेथाम् अशीशतध्वम् अशीशते अशीशतावहि अशीशतामहि। लृङि परस्मैपदपक्षे अशातयिष्यत् अशातयिष्यताम् अशातयिष्यन् अशातयिष्यः अशातयिष्यतम् अशातयिष्यत अशातयिष्यम् अशातयिष्याव अशातयिष्याम। आत्मनेपदपक्षे अशातयिष्यत अशातयिष्येताम् अशातयिष्यन्त अशातयिष्यथाः अशातयिष्येथाम् अशातयिष्यध्वम् अशातयिष्ये अशातयिष्यावहि अशातयिष्यामि। अग्रे कथयति गतौ तु नाम गत्यर्थकः यदा अस्य धातोः भवति तदा तु गाः शादयति गोविन्दः नाम गोविन्दः श्रीकृष्णः गाः शादयति कोऽर्थः गमयति इत्यर्थः। नाम गमनं कारयति तासाम् अथवा तेषां गवाम्। अतः अस्मिन् पक्षे शादयति शादयतः शादयन्ति शादयसि शादयथः शादयथ शादयामि शादयावः शादयामः। परस्मैपदपक्षे शादयते शादयेते शादयन्ते शादयसि शादयेथे शादयध्वे शादये शादयावहे शादयामः इति आत्मनेपदे लटि। लिटि शादयाञ्चकार शादयाञ्चक्रतुः शादयाञ्चक्रुः शादयाञ्चकर्थ शादयाञ्चक्रतुः शादयाञ्चक्र शादयाञ्चकार शादयाञ्चकर शादयाञ्चकृव शादयाञ्चकृम। भुवि लिटि शादयां बभूव शादयां बभूवतुः शादयां बभूवतुः बभूवुः शादयां बभूविथ शादयां बभूवथुः शादयां बभूव शादयां बभूव शादयां बभूविव शादयां बभूविम। असि लिटि शादयामास शादयामासतुः शादयामासुः शादयामासिथ शादयामासथुः शादयामास शादयामास शादयामासिव शादयामासिम। ततः अग्रे आत्मनेपदपक्षे शादयाञ्चक्रे शादयाञ्चक्राते शादयाञ्चक्रिरे शादयाञ्चक्रिषे शादयाञ्चक्राथे शादयाञ्चक्रिढ्वे शादयाञ्चक्रे शादयाञ्चक्रिवहे शादयाञ्चक्रिमहे। लुटि परस्मैपदपक्षे शादयिता शादयितारौ शादयितारः शादयितासि शादयितास्थः शादयितास्था शादयितास्मि शादयितास्वः शादयितास्मः। आत्मनेपदपक्षे शादयिता शादयितारौ शादयितारः शादयितासे शादयितासाथे शादयिताध्वे शादयिताहे शादयितास्वहे शादयितास्महे। लृडि परस्मैपदपक्षे शादयिष्यति शादयिष्यतः शादयिष्यन्ति शादयिष्यसि शादयिष्यथः शादयिष्यथ शादयिष्यामि शादयिष्यावः शादयिष्यामः। आत्मनेपदपक्षे
शादयिष्यते शादयिष्येते शादयिष्यन्ते शादयिष्यसे शादयिष्येथे शादयिष्यध्वे शादयिष्ये शादयिष्यावहे शादयिष्यामहे। लोटि परस्मैपदपक्षे शादयतु शादयतात् शादयतां शादयन्तु शादय शादयतात् शादयतं शादयता शादयानि शादयाव शादयाम। आत्मनेपदपक्षे शादयतां शादयेतां शादयन्तां शादयस्व शादयेथां शादयध्वं शादयै शादयावहै शादयामहै। लङि परस्मैपदपक्षे अशादयत् अशादयत् अशादयताम् अशादयन् अशादयः अशादयतम् अशादयता अशादयम् अशादयाव अशादयाम। आत्मनेपदपक्षे अशादयता अशादयेताम् अशादयन्ता अशादयथाः अशादयेथाम् अशादयध्वम् अशादये अशादयावहि अशादयामहि। विधिलिङ्गि परस्मैपदपक्षे शादयेत् शादयेतां शादयेयुः शादयेः शादयेतं शादयेता शादयेयं शादयेव शादयेम। आत्मनेपदपक्षे शादयेता शादयेयातां शादयेरन् शादयेथाः शादयेयाथां शादयेध्वं शादयेय शादयेवहि शादयेमहि। श्रीलिङ्गि परस्मैपदपक्षे शाद्यात् शाद्यास्तां शाद्यासुः शाद्याः शाद्यास्तं शाद्यास्ता शाद्यासं शाद्यास्व शाद्यास्म। आत्मनेपदपक्षे शादयिषीष्ट शादयिषीयास्तां शादयिषीरन् शादयिषीष्ठाः शादयिषीयास्थां शादयिषीढ्वं शादयिषीय शादयिषीवहि शादयिषीमहि। लुङि परस्मैपदपक्षे अशीषदत् अशीषदताम् अशीषदन् अशीषदः अशीषदतम् अशीषदता अशीषदम् अशीषदाव अशीषदाम। आत्मनेपदपक्षे अशीषदता अशीषदेताम् अशीषदन्ता अशीषदथाः अशीषदेथाम् अशीषदध्वम् अशीषदे अशीषदावहि अशीषदामहि। लृङि परस्मैपदपक्षे अशादयिष्यत् अशादयिष्यताम् अशादयिष्यन् अशादयिष्यः अशादयिष्यतम् अशादयिष्यता अशादयिष्यम् अशादयिष्याव अशादयिष्याम। आत्मनेपदपक्षे अशादयिष्यता अशादयिष्येताम् अशादयिष्यन्त अशादयिष्यथाः अशादयिष्येथाम् अशादयिष्यध्वम् अशादयिष्ये अशादयिष्यावहि अशादयिष्यामहि। इति शदेरगतौतः इत्यस्य प्रत्युदाहरणविषये अपि विचारितम्। अग्रे इदानीं तत्र रुहबीजजन्मनि प्रादुर्भावे च इति योऽयं धातुः भुवादिगणे पठितः तद्विषये विशेषः उच्यते। सूत्रं पठ्यते। रुहः पोऽन्यतरस्याम् इत्यस्ति। तत्र रुहः इति षष्ठ्यन्तं भवति, पाः इति द्वितीयं पदं प्रथमान्तं भवति, अकारः तत्र उच्चारणार्थकः भवति। अन्यतरस्याम् इति तत्र विकल्पद्योतकं विभक्तिप्रतिरूपकम् अव्ययं भवति। व्याख्याता कथयति णविति शेषपूरणं मूले उक्तं खलु णौ तावदेव। नाम णौ परतः रुह इति धातोः पकारान्तादेशः भवति इति सूत्रस्य अर्थः। समीचीनम्। अतः रुह णिच् रुह इ हकारस्य पकारः रुप इ तत्र लघुपदगुणे सति रोप् इ रोपि अपि च अयं विकल्पेन भवति आदेशः। अतः पक्षे रोहयति इत्यपि भविष्यति। अत एव मूले रूपद्वयं दृश्यते, रोपयति रोहयति। आदौ पत्वपक्षे रूपाणि पश्यामः। तत्र लटि परस्मैपदपक्षे रोपयति रोपयतः रोपयन्ति रोपयसि रोपयथः रोपयथ रोपयामि रोपयावः रोपयामः। आत्मनेपदपक्षे रोपयते रोपयेते रोपयन्ते रोपयसे रोपयेथे रोपयध्वे रोपये रोपयावहे रोपयामहे। लिटि परस्मैपदपक्षे रोपयाञ्चकार रोपयाञ्चक्रतुः रोपयाञ्चक्रुः रोपयाञ्चकर्थ रोपयाञ्चक्रतुः रोपयाञ्चक्र रोपयाञ्चकार रोपयाञ्चक्र रोपयाञ्चकृव रोपयाञ्चकृम। भुविलिटि रोपयां बभूव रोपयां बभूवतुः रोपयां बभूवुः रोपयां बभूविथ रोपयां बभूवत्थुः रोपयां बभूव
रोपयां बभूव रोपयां बभूविव रोपयां बभूविम असिलिटि रोपयामास रोपयामासतुः रोपयामासुः रोपयामासिथ रोपयामासथुः रोपयामास रोपयामास रोपयामासिव रोपयामासिम लुटि नैव लिटि आत्मनेपदपक्षे रोपयाञ्चक्रे रोपयाञ्चक्राते रोपयाञ्चक्रिरे रोपयाञ्चकृषे रोपयाञ्चक्राथे रोपयाञ्चकृध्वे रोपयाञ्चक्रे रोपयाञ्चक्रिवहे रोपयाञ्चक्रिमहे लुटि परस्मैपदपक्षे रोपयिता रोपयितारौ रोपयितारः रोपयितासि रोपयितास्थः रोपयितास्था रोपयितास्मि रोपयितास्वः रोपयितास्मः आत्मनेपदपक्षे रोपयिता रोपयितारौ रोपयितारः रोपयितासे रोपयितासाथे रोपयिताध्वे रोपयिताहे रोपयितास्वहे रोपयितास्महे लृटि परस्मैपदपक्षे रोपयिष्यति रोपयिष्यतः रोपयिष्यन्ति रोपयिष्यसि रोपयिष्यथः रोपयिष्यथ रोपयिष्यामि रोपयिष्यावः रोपयिष्यामः आत्मनेपदपक्षे रोपयिष्यते रोपयिष्यते रोपयिष्यन्ते रोपयिष्यसे रोपयिष्यथे रोपयिष्यध्वे रोपयिष्ये रोपयिष्यावहे रोपयिष्यामहे लोटि परस्मैपदपक्षे रोपयतु रोपयतात् रोपयतां रोपयन्तु रोपय रोपयतात् रोपयतं रोपयत रोपयाणि रोपयाव रोपयाम आत्मनेपदपक्षे रोपयतां रोपयेतां रोपयन्तां रोपयस्व रोपयेथां रोपयध्वं रोपयै रोपयावहै रोपयामहै लङि परस्मैपदपक्षे अरोपयत् अरोपयताम् अरोपयन् अरोपयः अरोपयतम् अरोपयत अरोपयम् अरोपयाव अरोपयाम आत्मनेपदपक्षे अरोपयत अरोपयेताम् अरोपयन्त अरोपयथाः अरोपयेथाम् अरोपयध्वम् अरोपये अरोपयावहि अरोपयामहि लङि क्षन्तव्य विधिलिङ्गि परस्मैपदपक्षे रोपयेत् रोपयेतां रोपयेयुः रोपयेः रोपयेतं रोपयेत रोपयेयं रोपयेव रोपयेम आत्मनेपदपक्षे रोपयेत रोपयेयातां रोपयेरन् रोपयेथाः रोपयेयाथां रोपयेध्वं रोपयेय रोपयेवहि रोपयेमहि आशीर्लिङ्गि परस्मैपदपक्षे रोप्यात् रोप्यास्तां रोप्यासुः रोप्याः रोप्यास्तं रोप्यास्त रोप्यासं रोप्यास्व रोप्यास्म आत्मनेपदपक्षे रोपयिषीष्ट रोपयिषीयास्तां रोपयिषीरन् रोपयिषीष्ठाः रोपयिषीयास्थां रोपयिषीध्वं रोपयिषीय रोपयिषीवहि रोपयिषीमहि लुङि परस्मैपदपक्षे अरूरुपत् अरूरुपताम् अरूरुपन् अरूरुपः अरूरुपतम् अरूरुपत अरूरुपम् अरूरुपाव अरूरुपाम आत्मनेपदपक्षे अरूरुपत अरूरुपेताम् अरूरुपन्त अरूरुपथाः अरूरुपेथाम् अरूरुपध्वम् अरूरुपे अरूरुपावहि अरूरुपामहि लृङि परस्मैपदपक्षे अरोपयिष्यत् अरोपयिष्यताम् अरोपयिष्यन् अरोपयिष्यः अरोपयिष्यतम् अरोपयिष्यत अरोपयिष्यम् अरोपयिष्याव अरोपयिष्याम आत्मनेपदपक्षे अरोपयिष्यत अरोपयिष्येताम् अरोपयिष्यन्त अरोपयिष्यथाः अरोपयिष्येथाम् अरोपयिष्यध्वम् अरोपयिष्ये अरोपयिष्यावहि अरोपयिष्यामहि इति रूपाणि भवन्ति ततः पत्वाभावपक्षे रोहयति इति रूपं मूले दृश्यते तत्र लटि परस्मैपदपक्षे रोहयति रोहयतः रोहयन्ति रोहयसि रोहयत्थः रोहयथ रोहयामि रोहयावः रोहयामः आत्मनेपदपक्षे रोहयते रोहयेते रोहयन्ते रोहयसे रोहयेथे रोहयध्वे रोहये रोहयावहे रोहयामहे ततः लिटि परस्मैपदपक्षे रोहयाञ्चकार रोहयाञ्चक्रतुः रोहयाञ्चक्रुः रोहयाञ्चकर्थ रोहयाञ्चक्रतुः रोहयाञ्चक्र रोहयाञ्चकार रोहयाञ्चकर रोहयाञ्चकृ रोहयाञ्चकृम भुविलिटि रोहयां बभूव रोहयां बभूवतुः रोहयां बभूवुः रोहयां बभूविथ रोहयां बभूवथुः रोहयां बभूव रोहयां बभूव रोहयां बभूविव रोहयां बभूविम असिरिटि रोहयामास रोहयामासतुः रोहयामासुः रोहयामासिथ रोहयामासथुः रोहयामास रोहयामास रोहयामासिव रोहयामासिम आत्मनेपदपक्षे लिटि रोहयाञ्चक्रे रोहयाञ्चक्राते रोहयाञ्चक्रिरे रोहयाञ्चकृषे रोहयाञ्चक्राथे रोहयाञ्चकृध्वे रोहयाञ्चक्रे रोहयाञ्चकृवहे रोहयाञ्चकृमहे ततः
लुटि परस्मैपदपक्षे रोहयिता रोहयितारौ रोहयितारः रोहयितासि रोहयितास्थः रोहयितास्था रोहयितास्मि रोहयितास्वः रोहयितास्मः आत्मनेपदपक्षे रोहयिता रोहयितारौ रोहयितारः रोहयितासे रोहयितासाथे रोहयिताद्वे रोहयिताहे रोहयितास्वहे रोहयितास्महे लृटि परस्मैपदपक्षे रोहयिष्यति रोहयिष्यतः रोहयिष्यन्ति रोहयिष्यसि रोहयिष्यथः रोहयिष्यथ रोहयिष्यामि रोहयिष्यावः रोहयिष्यामः आत्मनेपदपक्षे रोहयिष्यते रोहयिष्येते रोहयिष्यन्ते रोहयिष्यसे रोहयिष्येथे रोहयिष्यद्वे रोहयिष्ये रोहयिष्यावहे रोहयिष्यामहे लोटि परस्मैपदपक्षे रोहयतु रोहयतात् रोहयतां रोहयन्तु रोहय रोहयतात् रोहयतं रोहयता रोहयाणि रोहयाव रोहयाम आत्मनेपदपक्षे रोहयतां रोहयतां रोहयेतां रोहयन्तां रोहयस्व रोहयेथां रोहयध्वं रोहयै रोहयावहै रोहयामहै लङि परस्मैपदपक्षे अरोहयत् अरोहयताम् अरोहयन् अरोहयः अरोहयतम् अरोहयत अरोहयम् अरोहयाव अरोहयाम आत्मनेपदपक्षे अरोहयत अरोहयेताम् अरोहयन्त अरोहयथाः अरोहयेथाम् अरोहयध्वम् अरोहये अरोहयावहि अरोहयामहि विधिलिङ्गि परस्मैपदपक्षे रोहयेत् रोहयेतां रोहयेयुः रोहयेः रोहयेतं रोहयेत रोहयेयं रोहयेव रोहयेम आत्मनेपदपक्षे रोहयेत रोहयेयातां रोहयेरन् रोहयेथाः रोहयेयाथां रोहयेध्वं रोहयेय रोहयेवहि रोहयेमहि आशीलिङ्गि परस्मैपदपक्षे रोह्यात् रोह्यास्तां रोह्यासुः रोह्याः रोह्यास्तं रोह्यास्त रोह्यासं रोह्यास्व रोह्यास्म आत्मनेपदपक्षे रोहयिषीष्ट रोहयिषीयास्तां रोहयिषीरन् रोहयिषीष्ठाः रोहयिषीयास्थां रोहयिषीढ्वं रोहयिषीय रोहयिषीवहि रोहयिषीमहि लुङि परस्मैपदपक्षे अरूरुहत् अरूरुहताम् अरूरुहन् अरूरुहः अरूरुहतम् अरूरुहत अरूरुहम् अरूरुहाव अरूरुहाम आत्मनेपदपक्षे अरूरुहत अरूरुहेताम् अरूरुहन्त अरूरुहथाः अरूरुहेथाम् अरूरुहध्वम् अरूरुहे अरूरुहावहि अरूरुहामहि लृङि परस्मैपदपक्षे अरोहयिष्यत् अरोहयिष्यताम् अरोहयिष्यन् अरोहयिष्यः अरोहयिष्यतम् अरोहयिष्यत अरोहयिष्यम् अरोहयिष्याव अरोहयिष्याम आत्मनेपदपक्षे अरोहयिष्यत अरोहयिष्येताम् अरोहयिष्यन्त अरोहयिष्यथाः अरोहयिष्येथाम् अरोहयिष्यध्वम् अरोहयिष्ये अरोहयिष्यावहि अरोहयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे तत्र डुक्रीय द्रव्यविनिमये इति धातुः अस्माभिः क्रियादिगणे पठितः एवं खलु तद्विषये विशेषः वक्ष्यते किञ्च तत्र इङ् अध्ययने अदादिगणे पठितः जीजये इति भ्वादिगणे पठितः इति एतेषां त्रयाणां धातूनां विषये विशेषः अग्रे उच्यमानः वर्तते। तत्र आदौ तावत् सूत्रमुच्यते क्रीं जीनाङ् इत्यस्ति क्रीं जीनाङ् इति तत्र क्रीं जीनाम् इति षष्ठ्यन्तं पदं भवति षष्ठीविभक्तेः बहुवचनान्तं भवति णौ इति सप्तम्यन्तं भवति सप्तमीविभक्तेः एकवचनान्तं भवति तत्र आम् व्याख्याता कथयति डुक्रीय द्रव्यविनिमये इङ् अध्ययने जीजये एषां द्वन्द्वः कथं क्रीश्च इञ्च जिश्च क्री इङ् अनयोः तु सवर्णदीर्घः भवति क्रीं जि नाम इतरेतरयोः द्वन्द्वः भवति अतः क्रीं जयः तेषां क्रीं जीनाम् एवं विग्रहः अवगन्तव्यः त्रयः अत्र धातवः भवन्ति सम्यक् तत्र
एच आत्वम् इति मूले उक्तं खलु येषाम् एचः आत्वं स्याण्णां कुतः एचः आत्वमिति अर्थः लभ्यते कथयति आदेच् उपदेशेषिति इत्यतस्तदनुवृत्तेरिति भावः इति समीचीनम् अतः धातुत्रयस्यापि एकमेकं रूपं कथयन्नस्ति आदौ क्रापयति जापयति अध्यापयति परन्तु तदेव आशीर्लिङ्गं यावत् वयं धातुत्रयस्यापि रूपाणि वदिष्यामः तदनन्तरं वयं लुङि अत्र कश्चन विशेषः वक्ष्यते तं विशेषं द्रक्ष्यामः आदौ क्रापयति इति पश्यामः अत्र क्री धातोः णिच् भवति ततः प्रकृतसूत्रेण किमुक्तं क्रीं जीनां णौ इति येषाम् एचः आत्मम् एचः एव अत्र आत्मं भवति इति स्मर्तव्यं वा न वा तथा चेत् क्रीं नाम डुक्रिय द्रव्यविनिमये तत्र क्री भवति क्री एतदनन्तरं णिच् भवति एचः चेत् आत्वं तर्हि प्रकृते क्री इति धातोः यः ईकारः वर्तते तस्य तु एचि अन्तर्भावः नास्ति खलु वा न वा तर्हि कथं वा एचः आत्वम् इति अत्र उच्यते इति अत्र द्रष्टव्यं वर्तते क्रापयति जापयति तत् सत्यं यतोहि आदौ एचा तत्र भाव्यम् येषाम् एचः आत्वं स्याण्णौ इति खलु उच्यमानं वर्तते तत् सम्यगेव उच्यते एच् कथं लभ्यते इति चेत् क्री एतस्मात् परतः णिच् भवति खलु णिचि सति अचोण्यणिति इत्यनेन वृद्धिः किल जायते एवं किल क्रै इति भवति इदानीं प्रकृते आयादेशः न भवति परन्तु अस्य एचः स्थाने आत्वं भवति अतः क्रा इ ततः आदन्तलक्षणः पुक् भवति तदेव कथयन्नस्ति व्याख्याता क्रापयति जापयति आत्वे पुकु इति अस्तु तर्हि क्रापि इति धातुः सिद्धः भवति आम् अत्र अयमपि विचारः भवितुमर्हति नाम एचः एव आत्वं कुतः साक्षात् ईकारस्य आत्वं कुतो न विधीयेत इचेत् सूत्राणां यथा यथं प्राप्तिक्रमः आत्वस्य वृद्धिः कदाचित् अपवादत्वं भजते वा अथवा अन्या काचित् अत्र दृष्टिः अस्ति इति अग्रे यदि विशेषः आगच्छति तर्हि द्रक्ष्यामः अन्यथा आत्वस्य वृद्धिः अपवादः सा प्रवर्तते एव अचुण्यणिति इति अतः ऐ इत्येतस्य स्थाने आत्वं भवति पुक् लभ्यते पुकि सति क्रापि इति धातुः लभ्यते इति सद्यः भवतु कश्चन विशेषः यदि अस्ति तर्हि सः अग्रे उच्येत कदाचित् भवतु तर्हि क्रापि इत्येतस्य लटिपरस्मैपदपक्षे क्रापयति क्रापयतः क्रापयन्ति क्रापयसि क्रापयथः क्रापयथः क्रापयामि क्रापयावः क्रापयामः आत्मनेपदपक्षे क्रापयते क्रापयेते क्रापयन्ते क्रापयसे क्रापयेथे क्रापयध्वे क्रापये क्रापयावहे क्रापयामहे लिटिपरस्मैपदपक्षे अस्तु लिटः आरभ्य अस्य धातोः यानि रूपाणि भवन्ति तानि रूपाणि वयम् अग्रिमे पाठे पठिष्यामः अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंह्रियते मङ्गलं कुर्मः श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हर्तिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च
णिच् प्रकरणस्यास्य अस्माकं क्रमे एषः तत्र त्रयोदशः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।